गोविन्दे देहि भक्तिं भवति च भगवन् ऊर्जितां निर्निमित्तां निर्व्याजां निश्चलां सद्गुणगणप्रभृतिं शाश्वतीं वासुदेव विष्णोरत्युत्तमत्वात् अखिलगुणगणैस्तत्र भक्तिं गरिष्ठाम् आश्लिष्टे श्रीधराभ्याम् अमुमथ परिवारात्मना सेवकेषु यः सन्धत्ते विरिञ्चि श्वसन विहगपानन्तरुद्रेन्द्रपूर्वे स्वाध्यायं स्तारतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्तम् तत्त्वज्ञानमुक्तिभाजः सुखैः गुरो योग्यता तारतम्याद् आधत्से मिश्रबुद्धिं स्त्रिदिवनिरय भूगोचरान् नित्यबद्धान् तामिश्रान्धादिकाख्ये तमसि सुबहुलं दुःख यस्यन्यथा ज्ञान् विष्णोराज्ञाभिरिक्तं श्रुतिशतमितिहासादि चाकर्णयामः।